रामानुजाय नमः। ब्रह्मांडपुराणे श्रीवेंकटाचलमाहात्म्ये श्रीनारदवचने श्रीमता हनुमता प्रोक्तः श्रीवेंकटेशस्तवराजः रयर्श्रीरामशर्मणा अद्य अनुलिखितः यादवाद्रौ स्थिरवासरः वेंकटेश जयंती कन्याश्रवण नक्षत्रम शुभ मध्याह्नः श्री हरि ओम। श्री वेंकटेशस्तवराजः श्रीनारदोक्तः कुरु वेंकटरक्षणम् कुरु वेंकटरक्षणम्। मुनिर्हनुमान् देवस्य लोकवन्द्यस्य वैहरेः पारिजातप्रसूनानां निचयैः पूरिताञ्जलीन् अर्पयन् वेङ्कटेशस्य पादाम्भोजयुगे रमे। जगौ जगत्तारयितुं वेङ्कटस्तवराजकम् अरमे इत्यत्र अरं सुखं मातीति अरमम्। हनुमानुवाच नित्योत्सवाय नित्याय सत्यज्ञानस्वरूपिणे नमो वेङ्कटनाथाय मम नाथाय ते नमः। कलौ कल्मषचित्तानां प्राणिनां मन्युपञ्जरम् भञ्जयित्वा भवाम्बोधौ कुरु वेङ्कटलक्षणम्। जाग्रत् स्वप्न सुषुप्तीनाम् अवस्थात्रय भेदतः मूढस्य जीवलोकस्य बाल्य कौमारयौवनैः विषयासक्तचित्तस्य कुरु वेङ्कटरक्षणम्। मनोवाक्काय कर्मभ्यः कुर्वतो अहर्निशन्तकम् कर्मज्ञानेन्द्रियैर्वेगात् विषयेष्वनुपातिभिः वर्तमानस्य संसारे कुरु वेङ्कटरक्षणम्। स्नानसन्ध्याविहीनस्य विषयासक्तचेतसः विमुखस्य पदाम्भोजे ते विमुखस्य पदाब्जे भ्रमतो हर्निशम्भुवि अद्यस्य पशुबुद्धेश्च कुरु वेङ्कटरक्षणम्। भवदर्चाविहीनस्य पञ्चयज्ञाद्य कुर्वतः उपेक्षकस्य अतिथीनां नित्यं मिष्टान्नमस्ततः शिष्णोदरपरस्य त्वं कुरु वेङ्कटरक्षणम्। श्रौतस्मार्त अग्निहीनस्य अग्निसाध्य क्रियादिभिः अमाश्राद्धादि अकर्तुश्च हव्यकव्यविलोपिनः इच्छतश्चैव सौख्यं च कुरु वेङ्कटरक्षणम्। पितुश्राद्धविहीनस्य सोदरं भरणस्य च पाकभेदं पङ्क्तिभेदं पक्षपातं च कुर्वतः
इच्छतः पुत्रधारेषु कुरु वेङ्कटरक्षणम्। अपात्रे पात्रबुद्ध्या तु पात्रे च अपात्रबुद्धिता जुगुप्सया च धिक्कारात् दगतः अवज्ञयापि च ऐश्वर्यपदमत्तस्य कुरु वेङ्कटरक्षणम्। सभायां सभ्यलोकेषु संस्थितेषु महत्त्वपि वेदशास्त्रार्थ तत्त्वज्ञेषु अहङ्कारपरस्य च इच्छतो अभ्यर्हणं चाग्रे कुरु वेङ्कटरक्षणम्। चित्वा आचारं स्ववर्णोक्तं केवलोदरपूर्तये सेवया लेख्यवृत्त्या च नीचवर्णाश्रयेण च कुक्षिम्भरस्य तत्पापात् कुरु वेङ्कटरक्षणम्। मठस्थ अधिपतिर्भूत्वा देवब्राह्मणदूषणम् अधिकारं देवतानां पौरोहित्यं च कुर्वतः ग्रामयाज्याकृतश्चापि कुरु वेङ्कटरक्षणम्। देवध्वजगुरुप्राज्ञ निन्दनं कुर्वतो महत् मातापित्रोः परित्यक्तुः श्वश्रूश्वशुरयोस्तथा कुर्वतो वञ्चनं पापात् कुरु वेङ्कटरक्षणम्। दिवापर्वसु सन्ध्यासु रजस्सु श्राद्धपर्वसु उपवासे अऋतौ भार्या गच्छतो अज्ञानिनः पशोः कामुकस्य परस्त्रीषु कुरु वेङ्कटरक्षणम्। घनान्नं गणिकान्नं च दत्तं यत् ग्रामयाचकात् भूतप्रेतपिशाचानाम् उद्दिश्य त्यक्तमेव च बलेर्नीराजितान्नं च निन्दितानां तथैव च भुञ्जतो बहुदुर्बुद्धेः कुरु वेङ्कटरक्षणम्। कन्या गो अज अवि महिषी खराश्व उष्ट्रादिविक्रयम् स्नुषा भार्या सुतानां च निर्वयजात् त्यागमेव च तिलैक्षूयन्त्रकरणं कुर्वतो बहुदुर्मतेः तैलादिविक्रयं कर्तुः कुरु वेङ्कटरक्षणम्। एकादश्याम् अन्नमत्तुः अनूल्लङ्घ्य च पारणं कुर्वतश्च तथा तस्यां दिवास्वापं च कुर्वतः मूढस्य मत्प्रबोधेन कुरु वेङ्कटरक्षणम्। पाठे पुराणे वेदे च पारायणपरेऽपि च गीता सहस्रपठने व्रते च हरिपूजने हरेर्नीराजने काले स्मरणे च भवत्यपि अनादरणशीलस्य कुरु वेङ्कटरक्षणम्। पत्रं पुष्पं फलं शाकम् आपो यावत् भवेद्गृहे तन्मात्रेणापि ह्यतिथीन् आगतान् स्वगृहं प्रति असन्तोषयतो लोकान् यतीन् साधुजनानपि। क्रियामूढस्य दुर्बुद्धेः कुरु वेङ्कटरक्षणम्। आशया धनिकद्वारी निवासात् भ्रंशितादपि नीचसेवा
अनुप्राप्य स्वामिन् धन्योऽसि सुप्रदा वरेण्यो दातृवर्यस्त्वम् इति तान् पुरुषानपि स्तुत्वा कुक्षिं पूरयतः कुरु वेङ्कटरक्षणम् पैशून्यं चैव दैन्यं च सदा वेश्यानुकूलनं सामर्थ्येन तथा कृत्वा तन्मूलेन उपजीवनं कुर्वतः असाधु कर्माणि कुरु वेङ्कटरक्षणम् नट नर्तक विद्यासु स्वाभिचारक्रियासु च जारचौर्यद्यूतकेषु लोलुपस्य दुरात्मनः हिंसायोगात् द्विजस्त्रीणां महापातकिनो मदात् उपपातकयुक्तस्य कुरु वेङ्कटरक्षणम् अग्निं गरं च शस्त्रं च पाषाणगलबन्धनं प्रयुज्य कुर्वतो हिंसां जारगर्भान् निपात्य च पतिवश्यं सपत्नीनां विद्वेषं च परस्परं मित्रभेदं कूटसाक्ष्यम् अन्याय्यं व्यवहारके कुर्वतो द्रव्यलोभेन कुरु वेङ्कटरक्षणम् विश्वस्य चारिणीं पत्नीं यो नियोगेन लोभतः जारे पुत्रान् लालयतः ज्ञात्वा पत्नीं च चारिणीं स्ववंशपतितं कृत्वा स्ववंशं पतितं कृत्वा अधः पातयतः पितॄन् नाशकस्य स्ववंश्यानां कुपात्रस्य अघकारिणः पतितस्य महापापात् कुरु वेङ्कटरक्षणम् ऋणापहरणं कर्तुः निक्षेपहरणं तथा बलात्कृष्य परस्त्रीणां स्वर्ण रौप्य सुवाससां देवब्रह्मपरस्वानां विच्छेदं कुर्वतस्तथा उत्थाय च उषः काले सदा च अनृतवादिनः सदा परुषभावस्य सदा वै दुर्मुखस्य च शशस्य च अतिमूर्खस्य कुरु वेङ्कटरक्षणम् दातुं भोक्तुं च लुब्धस्य विभवे सम्भवत्यपि परान्न परिपुष्टस्य कथन्नं भुञ्जतो गृहे संक्षिप्य संग्रहं कर्तुः कणशोऽपि अनुशो महति भूमौ निक्षिप्य तच्चार्थं रक्षतोऽपि पिशाचवति अधातुः अपि च अभोक्तुः कुरु वेङ्कटरक्षणम् जन्म मृत्युजरा यो रोगैः पीडितस्य अतिदुःखिनः बहुप्रजा संसक्तस्य दारिद्र्याच्च अतितीव्रतः न किञ्चित् प्राप्यमाणस्य पूर्वकर्मानुसारतः भ्रममाणस्य संसारे कुरु वेङ्कटरक्षणम् नानायोनिषु अनन्तासु नानाजातिषु केवलं भ्रामं न कुत्रापि प्राप्नुवानस्य तारकम् अर्थार्थं भ्रममाणस्य यन्त्रबद्धपशोरिव महामूढस्य दुर्बुद्धेः कुरु वेङ्कटरक्षणम् साधुसेवाविहीनस्य दुष्टसङ्गपरस्य च स्ववर्णपरिहारस्य
सदा दुर्मार्गवर्तिनः संसारे गह्वरे पत्नी पुत्रमित्र पशूद्भवे व्यसने तोद्यमानस्य पाशबद्धस्य वा पशोः आरक्ष्य रक्ष्यमाणस्य कुरु वेङ्कटरक्षणम् भूत्वा त्वं शरणं भुवन् दत्त्वा भक्तिं दृढाञ्जने तं पुनर्जन्म मरणे भजन्तं वेङ्कटेश्वरात् कृत्वा दासानुदासं त्वं कुरु वेङ्कटरक्षणम् तव प्रतिज्ञा मद्भक्ताः न नश्यन्तीत्यपि क्वचित् इति सञ्चिन्त्य प्राणान् सन्धारयन्नहं कृतप्रतिज्ञो देवेश कुरु वेङ्कटरक्षणम् किन्देव कुरुते माता क्षान्त्वा न अर्भकपालनं सर्वापराधान् त्वं क्षान्त्वा कुरु वेङ्कटरक्षणम् कृतापराधं न जनं यदि वेङ्कटरक्षसि प्रतिज्ञाते भक्तलोके कथमूर्जस्वला भवेत् येन अपराधस्त्वकृतः त्वत्प्रीतिः तत्परा इति चेत् न सन्ति त्रिषु लोकेषु शिक्षातो अनपराधिनः तस्मात् सर्वापराध्यर्थे त्वामहं शरणं गतः वेङ्कट अनन्यभावेन रक्ष रक्ष नमोऽस्तु ते। नारद उवाच इति प्रत्यञ्जलि स्तोत्रैः स्तुवन् वेङ्कटनायकम् रथाधिरूढं रमणं पूजयामास मारुतिः एवं श्री वेङ्कटाधीशो हि आञ्जनेयकरार्चितः नरौ वरं हनुमते सन्तुष्टस्य रमापतिः सन्तुष्टः स रमापतिः। श्रीनिवास उवाच साधुस्तुतोऽहं भवता पूजितश्च नमस्कृतः हनुमन् यस्त्वया प्रोक्तः तव राजोऽयमुत्तमः तेन मायाः करिष्यन्ति प्रातः प्रातर्दिने दिने सर्वपापविनिर्मुक्ताः भविष्यन्ति न संशयः। नारद उवाच वेङ्कटस्तव राजोऽयं सर्वाघौघविनाशनः पठतां शृण्वतां चैव मुक्तिफलप्रदः प्रातः स्नात्वा शुचिर्नित्यं भक्त्या यः पठते नरः हनूमतः प्रसादेन न तस्य आपद्भवेत् क्वचित् इति दत्तवरे देवे जगाम पुरतो रथः हनूमानपि देवाय नमस्कृत्य महात्मने वेङ्कटेशाय कर्पूरकदलीवनम् अन्वगात् इति श्रीब्रह्माण्डपुराणे श्रीवेङ्कटाचलमाहात्म्ये वेङ्कटेशस्तवराजः समाप्तः। द्वात्रिंशत् पापराशीन् दशविधजनता सञ्चितान् व्याधुनानः नित्यं श्रीवेङ्कटेशं नतदुरितहरं बोधयन् भक्तिभावैः देवश्रीमान् हनूमान् हिमवतैः यन् लोकरक्षैकहेतोः अद्यापि अस्मान् अपायात् अवनिजलगतान्
रामदासः समायाति इत्येकं श्रीरामशर्मणो मम पञ्चदशदिनाङ्कः दशमो मासः चतुरधिकद्विसहस्रम् ईसवी वर्षम् श्रीश्रीनिवासपरब्रह्मणे नमः श्रीमते रामानुजाय नमः इति अस्मत्प्रपितामह नगरीनरसिंहार्यलिखितं कागजपुस्तकम् अनुसृत्य मया अद्य श्रीरामशर्मणा अनुलिखितं पूर्वं सप्तदशदिनाङ्के पञ्चममासे पञ्चाशीत्यधिक एकोनविंशतिशतके पुनः द्वादशदिने दशमे मासी अद्य चतुर्विंशत्यधिक द्विसहस्र ईसवी वर्षे देवनागर्या लिखितं श्रीः ओम श्रीमते रामानुजाय नमः श्री वेंकटेश प्रसाद सिद्धिरस्तु श्री आंजनेय प्रसाद सिद्धिरस्तु।